श्री दत्तात्रेय द्वादशनामस्तोत्र। प्रथमं तु महायोगी, द्वितीयः प्रभुरीश्वरः, तृतीयश्च त्रिमूर्तिश्च, चतुर्थो ज्ञानसागरः, पंचमो ज्ञानविज्ञानम्, षष्ठस्य सर्वमङ्गलम्, सप्तमे पुण्डरीकाक्षो, अष्टमो देववल्लभ, नवमो नन्ददेवेश, दशमो नन्ददायकः, एकादश महारुद्रो, द्वादशं करुणाकरः। एतानि द्वादश नामानि दत्तात्रेयमहात्मनः, मन्त्रराजेति विद्यातं, दत्तात्रेयो हरः परः। क्षयापस्मारकुष्ठादि तापज्वरनिवारणम्, राजद्वारे महाघोरे, संग्रामेषु जलान्तरे, गिरेर्गुहं तरेरण्ये, व्याघ्रचोरभयादिषु, आवर्तनसहस्रेषु, लभते वाञ्छितफलम्। इति श्री दत्तात्रेय द्वादशनामस्तोत्र सम्पूर्णम्।